एकपञ्चाशः सर्गः इत्युक्त्वा हनुमांस्तत्र चेरकृष्णाजेनाम्बराम् अब्रवीता महाभागां तपसीं धर्मचारिणीम् इदं प्रविष्टा सहसा बिलन्तिमेरसंमृतम् पिपासा परिश्रान्ताः परिखिन्नाश्च सर्वशः महद्धरण्याविवरं प्रविष्टा स्म पिपासिताः इमां स्त्वेवं विधान् भावान् विवेदानद्भुतोपमान् दृष्ट्वा वयं प्रव्यथिता सम्भ्रान्ता नष्टचेतसः करकस्यैते काञ्चना वृक्षास्तरुणादित्यसन्निभाः शुचिन्यव्यवहाराणि मूलानि च फलानि च काञ्चनानि विमानानि राजतानि गृहाणि च तपनीयगवाक्षाणि मणिजालावृतानि च पुष्पितफलवन्तश्च पुण्यासुरभिगन्धयः इमे जाम्बूनदमयाः पादपाकस्य तेजसा काञ्चनानि च पद्मानि जातानि विमले जले कथं मत्स्याश्च सौवर्णा दृश्यन्ते सह कच्छपैः आत्मनस्त्वनो भावात्वा कस्य वैत्तत्तपोबलम् अजानतां नः सर्वेषां सर्वमाख्यातुमर्हसि एवमुक्ता हनुमता तापसे धर्मचारिणी प्रत्युवाच हनुमन्तं सर्वभूतहिते रता मयो नाम महातेजा मायावीवाणरर्षभ तेनेदं निर्मितं सर्वं मायया काञ्चनं वनं पुरा दानवमुख्यानां विश्वकर्मा बभूवः येनेदं काञ्चनं दिव्यं निर्मितं भवनोत्तमं स तु वर्षसहस्राणि तपस्तप्त्वा महद्वने पितामहाद्वरं लेभे सर्वमोषणसंधनं विधाय सर्वं बलवान् सर्वकामेश्वरस्तदा उवास सुखितकालं कच्चिदस्मिन्महावणे तमप्सरसि मायां सक्तं दानवपुङ्गवं विक्रम्यैवाशनिं गृह्य जघानेश पुरन्दरः इदं च ब्रह्मणा दत्तं हे मायैवनमुत्तमं शाश्वतकामभोगश्च गृहं चेदं हिरण्मयं दुहिता मेरुसावर्णेरहं तस्या स्वयं प्रभा इदं रक्षामि भवनं हे मायावानरोत्तम मम प्रियासखी हे मा नृत्तगीतविशारदा तया दत्तवरा चास्मि रक्षामि भवनं महत् किं कार्यं कस्य वा हेतो कान्ताराणि प्रपद्यथ कथं चेदं वनं दुर्गं युष्माभिरुपलक्षितम् शुचिन्यभ्यवहाराणि मूलानि च फलानि च
भुक्त्वा पीत्वा च पानीयं सर्वं मे वक्तुमर्हसि। इत्याशे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे एकपञ्चाशः सर्गः।